पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते भवते आपो वा अग्नेरायतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायुरायतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते असौ वै तपन्नपामायतनम् आयतनवान् भवते यो मुष्यतपत आयतनं वेद आयतनवान् भवते आपो वा अमुष्यतपत आयतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमः आयतनं वेद आयतनवान् भवते आपो वै चन्द्रमः आयतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते नक्षत्राणि वा अपामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनं वेद आयतनवान् भवते आपो नक्षत्राणामायतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवते यः पर्जन्यस्यायतनं वेद आयतनवान् भवते आपो वै पर्जन्यस्यायतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते संवत्सरो वा अपामायतनम् आयतनवान् भवते यत्संवत्सरस्यायतनं वेद आयतनवान् भवते आपो वै संवत्सरस्यायतनम् आयतनवान् भवते य एवं वेद यो पुनाहं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवः सुवरो ॐ नमो भगवते रुद्राय